ఓం శ్రీ దక్షిణామూర్తయ్యే నమ ఎన్నో జన్మాల పుణ్యఫలం ఉంటేనే గాని ఈ స్తోత్రం వినలేరు గురు అనుగ్రహం పొందాలంటే ఈ స్తోత్రం విన్నా చదివినా స్వామి అనుగ్రహం తప్పకుండా లభిస్తుంది దక్షిణామూర్తి స్వామివారి చిత్రపటమును ఐదు నిమిషాలు చూసినా చాలు మనకు తెలియని అనుభూతిని పొందవచ్చు చిన్నపిల్లలకు స్వామి చిత్రపటం చూపించి ధ్యానిస్తే జ్ఞానం సిద్ధిస్తుంది మరియు అన్నింట విజయం సాధిస్తారు అటువంటి ఈ స్తోత్రాన్ని భక్తి శ్రద్ధలతో పటిస్తే ఫలితం చెప్పతరమా ఓ शूर्वै शरणमहं प्रपद्ये विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवोद्भूतं यता निया यः इदं ूर्तये तस्मै श्रीगुरुमूर्तये न म इदम् श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदिदं प्राज्ञेर्विकल्पं पुनः मायाकल्पितदेशकालकलन कल्पितदेशकालकलनवैचित्र्यचित्रीकृतम् मायावीव विजृम्भयत्यपि महायोगी वयः स्वेच्छया तस्मै श्रीगुरुमूर्तये न इदं श्रीदक्षिणा तस्मै श्रीगुरुमूर्तये न इदं श्रीदक्षिणामूर्तये यस्यैव बासते, भासते साक्षात्तत्त्वमसीदिवे दवचसा यो बोधयत्याश्रितान् यस्साक्षात्करुणाद्भवेन्न पुनरावृत्तिर्भवाम्भोनिधो तस्मै श्रीगुरुमूर्तये न श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये ज्ञानाच्छिद्रघटोदरस्थितमहादीपप्रभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणत्वारा बहिःस्पन्दते जानामीति तमेव पान्तमनुभात्ये तत् समस्तम् जगत् तस्मै श्रीगुरुमूर्तये न मैदं श्रीदक्षिणामूतये देहं प्राणमपिन्द्रियण्यपि चलं बुद्धिं च शून्यं विदुः स्त्रीबालान्दजडोपमासहमिति वादिनः मायाशक्तिविलासकल्पितमहाव्यामोह संहारिणे तस्मै श्रीगुरु तस्मै श्रीगुरुमूतये न इदम् श्रीदक्षिणा राहुग्रस्तदिवाकरेन्दुस्रदृशो माया समच्छदनात् सन्मात्रः करणोपसंहरणतो यो भूत्सुषुप्त पुमान् प्रागस्वाप्समिति प्रबोधसमये यः प्रत्याभिज्ञायते तस्मै श्रीगुरुमूर्तये तस्मै श्रीगुरुमूर्तये न इदं श्रीदक्षिणामूर्तये बाल्यादिष्वपि जाग्रदादिषु तदा सर्वस्वस्तास्वपि व्यावृत्ता स्वनुपर्तमानमहमित्यम् तस्पुरम् तस्पुरंतं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये न मैदम् श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये न मैदम् श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामी सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राद्यात्मना वेदतः स्वप्ने जागृतिमाया एष पुरुषो माया परिभ्रामितः तस्मै श्रीगुरुमूर्तये न श्री मिदं श्रीदक्षिणा उरम्बां सनलो निलोम्बरमहर्नदो हिमांशुः पुमान् इत्यावादिचराचरात्मकमिदं यस्यैव मूर्त्याष्टकम् नान्यात् किञ्चन विद्यति विमृशतां यस्मात् परस्माद्विभो तस्मै श्रीगुरुमूर्तये तस्मै श्रीगुरुमूर्तये न मयिदं श्रीदक्षिणामूर्तये सर्वा तत्त्वमिति स्फुटीकृतमिदं यस्मादमुष्ंस्तवे तेन स्वाश्रवणात्तदर्थमननाध्यानाच्च सङ्कीर्तनात् सर्वा तत्त्वमहाविभूतिसहितम् चादिश्वरत्वम् स्वतः सीत्येतत्पुरुनष्टदा परिणतं चीत्येतत्पुरुनष्टदा परिणतं चैश्वर्यमव्याहतम् इति श्रीशङ्कराचार्यविरचितं दक्षिणामूर्तिस्तोत्रं सम्पूर्णम्